प्रियाणान्त्वा प्रियापतिगुं हवामहे निधीनान्त्वा निधिपतिगुं हवामहे वसो मम आहमजानि गर्भधमा त्वमजासि गर्भधम्म गायत्री त्रिष्टुप् जगत्या नुष्टुप्पङ्क्त्या सह बृहत्कृष्णिहा ककुप्सूचीभिः शम्यन्तु त्वा द्विपदा चतुःपदा त्रिपदा षट्पदाः विच्छन्दा सच्छन्दाः सूचीभिः शम्यन्तु त्वा सहस्तोमाः सहछन्दस आवृतः सह प्रमारिखयः सप्तदैव्याः पूर्वे काम्बन्ता मनुदृश्यधीरा अन्वालेभिरे रथयो नरस्मिन्ना यज्जाग्रतो दूरमुदैति दैवं तदु सुप्तस्य तथैवैति दूरं गमन् ज्योतिखान् ज्योतिरेकं तन्मे मनः शिवसङ्कल्पमस्तु येन कर्माण्यपशो मणिकीडो जजगे क्रीडवन्ति विदधे कुधीराः यदपूर्वं यक्षमन्तः प्रजानान्तन्मे मनः शिवसङ्कल्पमस्तु यत्प्रज्ञानमुत चेतो धृतिस्य ज्योतिरन्तरमृतं प्रजासु यस्मान्नरिते किञ्चन कर्म क्रियते तन्मे मनः शिवसङ्कल्पमस्तु येनेदं भूतं भुवनं भाविकृत्परिगृहीतममृतेन सर्वं येन जज्ञस्तायते सप्तहोता तन्मे मनः शिवसङ्कल्पमस्तु यस्मिन् ऋचाः सामजो गुङ्खे यस्मिन् प्रतिष्ठिता रथना भाविवाराः यस्मिश्चित्तागुं सर्वमोतं प्रजानां तन्मे मनः शिवसङ्कल्पमस्तु सुखारधिरसवानिवजन्मानुज्ञान्ये नीयते वेषुभिर्वाजिन इव रत्प्रतिष्ठन् जाराजिरन् याविष्ठन् तन्मे मनः शिवसङ्कल्पमस्तु हरिः ॐ मा सहस्रशीर्षा पुरुषः सहस्राक्षः सहस्रपात् सभूमिगुं सर्वतः पृथवात्यतिष्ठद्दशाङ्गुलं मा पुरुष एवेदगुं सर्वं यद्भूतं यच्च भाव्यं मा भूतामृतत्वासे शानो जदन्नेनातिरोहति एतावानस्य महिमातो यायास पुरुषः पादोऽस्य विषमा भूतानि त्रिपादस्य प्रीतन्दिवि त्रिपादूर्ध्व उदैत्पुरुषः पादोऽस्येह भवत्। पुनः ततो विघवं व्यकरामत्सासना नसने अभि ततो विराजायत विराजो अधिपूरुषः स जातो अत्यरिच्यत पश्चात् भूमिमातो पुरः तस्माद्यज्ञात् सर्वभूताः संवृतं पृथदाज्यं पशुस्ताश्चकरे वायव्या नारण्या ग्राम्याश्च ये तस्माद्यज्ञात् सर्वभूतारिचाः सामानि जज्ञिरे छन्दागुंसि जज्ञिरे तस्माद्यजुस्तस्माद्अजायत तस्माद्दशवा अजायन्त ये के चोभयादतः गावो ह जज्ञिरे तस्माज्जाता अजावयः तं जर्यं बरहिति प्रोक्षन् पुरुषं जातमग्रतः तेन देवा अयजन्त साध्य लिघायश्च ये यत्पुरुषं व्यदधुः कथिताभ्यकल्पयन्न मुखं किमस्यासीत् किं बाहु किमूरुपादा उच्येते ब्राह्मणस्य मुखमासीत् बाहुराजन्यः कृतः ऊरुतरस्य जलवैस्याः पद्भ्यागुं शूद्रो अजायत चन्द्रमा मनसो जातश्चक्षोः सूर्यो अजायत श्रोत्राद्वायुश्च प्राणश्च मुखादग्निराजायत नाभ्या आसीदन्तरिक्षगुं शीर्ष्णो द्यौः समवर्तत पद्भ्यां भूमिर्दिशः श्रोत्रात् तथा लोकान् अकल्पयन्न यत्पुरुषेण हविषा देवा जज्ञमतन्वत वसन्तोऽस्यासीदार्यं ग्रीष्म इध्मः शरद्धविः सप्तास्या सन्परिधाय श्रीः सप्तसमिधः त्रिताः देवा जज्ञन्तन्वाना अपतनन् पुरुषं पशुं मा जज्ञेन जज्ञमयजन्त देवास्तानि धर्माणि प्रथमान्या सन्न तेहनाकं महिमानः सजन्ता यत्र पूर्वे साध्याः सन्ति देवाः अद्भ्यः संवृताः पृथिव्यैरसाच्च विश्वकर्मणः समवर्तताग्रे तस्य त्वष्टा विदधद्रूपमेति तन्मर्त्यस्य देवत्वमाजानमग्रे वेदाहमेतं पुरुषं महान्तमादित्यवर्णन्तमसः परस्तात् तमेव विदित्वातिमृत्युमेति नान्यः पन्था विद्यते जनाय प्रजापतिश्चरति गर्भे अन्तरजायमानो बहुधा विजायते तस्य योनिं परिपश्यन्ति धीरा तस्मिन् हतस्तुर्भुवनानि विश्वा जो देवेभ्य आतपति जो देवानां पुरोहितः पूर्वो जो देवेभ्यो जातो नमो रुचाय ब्राह्मये रुचं ब्राह्मं च। यन्तो देवा अग्रे तदब्रुवन्न यस्वैवं ब्राह्मणो विद्या तस्य देवा असंवासे श्रीशते लक्ष्मीश्च पत्न्या वहोरात्रे पार्श्वे नक्षत्राणि रूपमश्विनौ व्यात्तं मा इष्णन्निखाड मुम्बैखाड सर्वलोकं वैखाड। हरि ओम। आशुषिशानो भृगवो न भीमो घनाघनः शोभनश्चरखणीनां संक्रन्दनो निमिघ एव वीरः शतगुंसेना अजयत्साकमिन्द्रः संक्रन्दनेन निमिखेण जिष्णुना जुत्कारेण दुष्यवनेन धृष्णुना तदिन्द्रेण जयत तत्सहध्वं युधो नर एकोहस्तेन कृष्णा स एकोहस्तैः सनिखङ्गिविर्वासी सगुंसृष्टा स युध इन्द्रो गणेन सगुंसृष्टाजित्सो मापा बाहुसर्दिव्रधन्वा प्रतिहिता वीरस्ता बृहस्पते परिलीया रथेन रक्षोहामितरा अपवादमानाः प्रभञ्जं सेनाः प्रमृडो जुधा जयन्नस्माद्भवेद्यवितारथानां बलविजयायस्तावीराः प्रवीराः सहस्वान्वाजी सहमान उग्रः अभिवीरो अभिषवा सहोजा चैत्रमिन्द्ररथमा तिष्ठ गोभित गोत्रभिदं गोभिदं वज्रबाहुं जयन्तमजप्रमृडन्तमोजसा इमगुं सजाता अनुवीरयत्वामिन्द्रग्रगुं सखायो अनुसगुं रभध्वं मा अभिगोत्राणि सहसा गाहमानो दयो वीरः शतमन्युरिन्द्रः दुष्यवनः प्रीतनाखाडयुज्योऽस्माकगुं सेना अवतु प्रयुत्सु इन्द्र आसान्नेता बृहस्पतिर्दक्षिणा जज्ञाः पुर एतु सोमः देवसेनानामभिभञ्जति नाञ्जयन्ति नामरुतो जन्त्वगरं इन्द्रस्य विष्णो वरुणस्य राज्ञ आदित्यानां मरुता गुंसर्द उग्रं महामनसां भुवनस्य वानां गोको देवानां जयता मुदस्थात उद्धरिघाय भगवन्ना युधान्यसर्वाणां भामकानां मानागुंसि उद्वृत्रहन्वाजिनां वाजिनां निद्रथानां जयतां जन्तु भोगाः अस्माकमिन्द्रः समृते कुध्वजे क्वसमाकञ्जा एकावस्था जयन्तु अस्माकं वीरा उत्तरे भवन्तु स्मा उदेवा अवदाहवेकु अमीकाञ्चित्तं। प्रतिलोभयन्ति गृहाणाङ्गान्यपवे परेहि अभिप्रेहि निर्दाहयत्सु शोकैरन्धेनामितरास्तमसा सचन्तां अवसृष्टा परापतरव्ये ब्रह्मसगुंसिते गच्छामितरान् प्रपद्य स्वमामि खान्कञ्चनोक्षिकः प्रेता जयता नर इन्द्रो वः शर्म गच्छतु उग्रावः सन्तु बाहवो नादृग्या जता सत असौ जासेना मरुतः परेभामव्यैति न ओजसा स्पर्धमाना ताङ्गुहततमसा पव्रतेन जधामि अन्यो अन्यन्न जानन्न जधरबाणाः सम्पतन्ति कुमारा ऋषिका इव तन्न इन्द्रो बृहस्पतिरदितिः शर्म गच्छतु विश्वाहा सर्व गच्छतु मर्माणिते वर्मणाच्छादयामि सोमस्त्वा राजामृते नानुवस्तां उरोर्वरीयो वरुणस्ते क्रीडोतु जयन्तन्त्वानुदेवा मदन्तु हरिः ॐ मा बिभ्राड्बृहत्पिबतु सौम्यं मध्वायुर्दधजिज्ञापाता भविघृतं मा वातयूतो यो अभिरक्षतितमाना प्रजाः कुपोकपुरुधा विराजति उदुत्यञ्जातवेदसं देवं वहन्ति केतवः दृशे विश्वाय सूर्यं तेना पावकचक्षसा भुरण्यन्तं जना अनु त्वं वरुण पश्यसि दैव्यावध्वर्यु आगतगुं रथेन सूर्यध्वचा मध्वाजगुं समञ्जाते तं प्रज्ञता जम्बेन शिरं देवानां तं प्रज्ञता पूर्वता विश्वते माता ज्येष्ठता तिं पराहिकादगुं सर्विदं प्रतीचीनं वृजनन्दोहसे धूलिमा सुञ्जयन्तमनुया सुवर्धसे अयं वेदश्चोदयत्प्रश्निगर्भा ज्योतिर्जरायु रजसो विमाने इममपागुं सङ्गमे सूर्यस्य शिशुन्न विपरा मतिभिरिहन्ति चितरं देवानामुदगादिनि पञ्चक्षुरमित्रस्य वरुणस्याग्नेः आप्राद्या वा पृथिवी अन्तरिक्षगुं सूर्य आत्मा जगतस्तुखश्च आन इडा विर्विदते सुसस्ते विषवान् नरः सविता देव एतु अभिजथा जुवानो मत्सथानो विश्वं जगदभिपितवे मनीखा जगद्यगच्छ वृत्रहन्नुदगा अभिसूर्य सर्वं तदिन्द्रदेवसे तरणिर्विश्वदर्शतो ज्योतिःक्रदसि सूर्य विश्वमाभासि रोचनम् तत्सूर्यस्य देवत्वं तन्महित्वम् अध्याकर्तोर्विततगुं सञ्जभार जदेदायुक्तहरितः सदस्थाद्रात्रि वासस्तानुते सीमस्मै तन्मित्रस्य वरुणस्य विचक्षे सूर्यो रूपं क्रीणुते रूपस्थे अनन्तमन्यदुषदस्य पाजः कृष्णमन्यधरितः। संभरन्ति बणमहासि सूर्यबणादित्यमहासि महस्ते सतो महिमा वनस्य तेद्धा देवमहासि सूर्यद्रवसामहासि तत्रा देवमहासि मह्ना देवानामसुरजः पुरोहितो विभुज्योतिरदाभ्यम् श्रायन्त इव सूर्यं विश्वेदिन्द्रस्य भक्षत वसूनि जाते जनमान ओजसा प्रतिभागन्नदीधिम अन्या देवा उदिता सूर्यस्य निरगुं हसः विपरीता निरवद्यात तन्नो मितरो वरुणो मामहन्तामदितिः सिन्धुः पृथिवी उदद्यौः आकृष्णेन रजसा वर्तमानो निवेशयन्नमृतं मर्त्यं च हिरण्ययेन सविता रथेन देवो जाति भुवनानि पश्यन्। हरि हरि ॐ वा भूर्भुवः स्वः नमस्ते रुद्रमन्यव उतो the इघवे नमः बाहुभ्यामुदते नमः राधे रुद्रशिवा तनूरघोरा पापकाशिनी तया नस्तन्वा सन्तमया गिरिसन्ताभिचाकशीः जामिकुं गिरिसन्तहस्ते बिभर्गस्तवे शिवाङ्गिरिप्रतां कुरु माहि पुंसीः पुरुखं जगत शिवेन वचसा त्वा गिरिसाक्षा वदामसि यथा नः सर्वमिज्जगदयक्ष्मागुं सुमना असत अद्यवोचदधिवक्ता प्रथमो दैव्योऽभिकक अहीश्च सर्वाण्डं भयं सर्वाश्च जातुधान्यो धराचीः परासुव असौ जस्ताम्रो अरुण उदबभ्रुः सुमङ्गलः ये चैनगुं रुद्रा अभितो दिक्षुश्रिताः सहस्रसो वैखागुंहेण ईमहे असौ जो वसर्पतिनीलग्रीवो विलोहितः उतैनं गोपा हरिसृन्नहरिसृन्नुदहार्जः सदृशो मृडयाति नः। नमोऽस्तु नीलग्रीवाय सहस्राक्षाय मीढुके अधोजे अस्य सतवानो हन्तेभ्यो करन्नमः। प्रमुञ्चधन्वनस्त्वमुभयो धाग्न्योर्यां जास्यते हस्त इभवः पराता भगवो वप विजयन्धनुः कपर्दिनो विशल्यो बाणवा उत अनेशन्नस्य जा इखव आभुरस्य निखङ्गधिः जाते हेतिर्मीढुष्टमहस्ते बभूवते धनुः तयास्मान् विश्वतस्त्वमायक्ष्माया परिभुज परिते धन्वनो हेतिरस्मान् वृणक्तु विश्वतः अतो ज इखुदिस्तावारे अस्मन्निहेहितं अवतत्यधानुष्वगुं सहस्राक्षसते बुधे निशीर्जशल्यानां मुगा शिवो नः सुमना भव। नमस्त आयुधाय नादताय विष्णवे उभाभ्यामुदते नमो बाहुभ्यान्तवधन्वने मानो महान्तमुपैतु। उक्षन्तमुदमानो अर्भकं मान उक्षन्तमुदमान उक्षितं मानो वधीः पितरं मोदमातरं मानः प्रियास्तन्वो रुद्ररीरिखः मानस्तोकेतनये मान आयुखिमानो गोकुमानो अस्मे कुरीरिखः मानो वीरान् रुद्रभामिनो वधिर्हविकमन्तः सदमिर्वा हवामहे नमो हिरण्यवाहवे सेनान्ये दिशां च पतये नमो नमो वृक्षेभ्यो हरिकेशेभ्यः पशूनां पतये नमो नमः शक्तिञ्जराय कृषिमते पतीनां पतये नमो नमो हरिकेशायो पवीतिने पुष्टानां पतये नमो नमो बभ्लुषाय व्याधिने नानां पतये नमो नमो भवस्य हेत्यै जगतां पतये नमो नमो रुद्राय तदायिने क्षेत्राणां पतये नमो नमः सूताय हन्त्यै वनानां पतये नमो नमो रोहिताय स्थपतये वृक्षाणां पतये नमो नमो भुवन्तये वारिवस्कृता यौखदीनां पतये नमो नमो मन्त्रिणे वाणिजाय कक्षाणां पतये नमो नम उच्चैर्घोषाय क्रन्दयते पतीनां पतये नमो नमः कृष्णाय दया धावते सत्त्वानां पतये नमो नमः सहमानाय निव्याधिन आव्याधिनीनां पतये नमो नमो निखङ्गिणे ककुभायस्ते नानां पतये नमो नमो निचेरवे परिचराय रण्यानां पतये नमो नमो वञ्चते परिवञ्चते स्थायूनां पतये नमो नमो निखङ्गिण इगुधिमते तस्कराणां पतये नमो नमः श्रीकायिभ्यो जिघागुंसद्भ्यो मुष्णातां पतये नमो नमो श्रीमद्भ्यो नक्तञ्चरद्भ्यो विकृन्तानां पतये नमः नम उष्णीकिणे गिरिचराय कुलुञ्चानां पतये नमो नम इगुमद्भ्यो धन्वायिभ्यश्च वो नमो नम आतन्वानेभ्यः प्रतिदधानेभ्यश्च वो नमो नम आयच्छद्भ्यो सद्भ्यश्च वो नमो नमो विसृजद्भ्यो विद्यद्भ्यश्च वो नमो नमः स्वपद्भ्यो जाग्रद्भ्यश्च वो नमो नमः शयानेभ्य आसीनेभ्यश्च वो नमो नमस्तिष्ठद्भ्यो धावद्भ्यश्च वो नमो नमः सभाभ्यः सभापतिभ्यश्च वो नमो नमो स्वेभ्यो स्वपतिभ्यश्च वो नमो नम आव्याधिनीभ्यो विविध्यन्तीभ्यश्च वो नमो नम उग्राभ्यस्त्रिगुंहतिभ्यश्च वो नमो नमो गणेभ्यो गणपतिभ्यश्च वो नमो नमो भ्रातेभ्यो भ्रातपतिभ्यश्च। गृत्सापतिभिश्चावो नमो नमो गृत्सेभ्यो गृत्सापतिभिश्चावो नमो नमो विरूपेभ्यो विश्वरूपेभ्यश्चावो नमो नमः सेनाभ्यः सेनानिभ्यश्चावो नमो नमो रतिभ्यो अरथेभ्यश्चावो नमो नमः क्षत्रिभ्यः संग्रहीतृभ्यश्चावो नमो नमो महद्भ्यो अर्भकेभ्यश्चावो नमः नमस्तक्षभ्यो रथकारेभ्यश्चावो नमो नमः कुलालेभ्यः कर्मारेभ्यश्चावो नमो नमो निखादेभ्यः पुञ्जिष्ठेभ्यश्चावो नमो नमः स्वनिभ्यो मृगायुभ्यश्चावो नमो नमः स्वभ्यः स्वपतिभ्यश्चावो नमो नमो भवाय च रुद्राय च नमः सर्वाय च पशुपतये च नमो नीलग्रीवाय च शितिकण्ठाय च नमः कपर्दिने च विप्तकेशाय च नमः सहस्राक्षाय च शतधन्वने च नमो गिरिशयाय च शिपिविष्टाय च नमो निदुष्टमाय चेकुमते च नमो ऋष्वाय च वामनाय च नमो बृहते च वर्खीयसे च नमो वृद्धाय च सवृधे च नमो ज्ञाय च प्रथमाय च नम आसवे चाजिराय च नमः शीघ्राय च शीभ्याय च नम ऊर्म्याय च वसवन्याय च नमो नादेयाय च द्वितीयाय च नमो ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय च परजाय च नमो मध्यमाय च प्रगल्भाय च नमो जघन्याय च बुध्न्याय च नमः शोभ्याय च प्रतिसर्जाय च नमो जाम्याय च क्षेम्याय च नमः श्लोक्याय च वसान्याय च नमः उर्वर्जाय च खल्याय च नमो वन्याय च कक्ष्याय च नमः स्रवाय च प्रतिस्रवाय च नमः आसुखेणाय च सुरथाय च नमः शूराय च भवेदिने च नमो विल्मिने च कवचिने च नमो वर्मिणे च वरुथिने च नमः श्रुताय च श्रुतसेनाय च नमो दुन्दुभ्याय च अनन्याय च नमो धृष्णवे च प्रमिषाय च नमो निखङ्गिणे चेकुदिमते च नमस्तीक्ष्णे कवे चायुधिने च नमः स्वायुधाय च सुधन्वने च नमः श्रुत्याय च पत्याय च नमः पाट्याय च नीप्याय च नमः कुल्याय च सरस्याय च नमो नादेयाय च वैशन्ताय च नमः कूप्याय च वट्याय च नमो वीर्याय च तप्याय च नमो मेघ्याय च विद्युत्याय च नमो वर्ख्याय च नमो वात्याय च रेक्म्याय च नमो वास्तव्याय च वास्तुपाय च नमः सोमाय च रुद्राय च। नमस्ताम्राय च ऋणाय च नमः। शङ्गवे च पशुपतये च नम उग्राय च भीमाय च नमो ग्रीवधाय च दूरे वधाय च नमो हन्त्रे च हनीयसे च नमो वृक्षेभ्यो हरिकेशेभ्यो नमस्ताराय नमः। शम्भवाय च मयो भवाय च नमः। शङ्कराय च मयस्कराय च नमः। शिवाय च शिवतराय च नमः। पार्जाय च वार्जाय च नमः। प्रतरणाय चोत्तरणाय च नमस्कीर्त्याय च कूल्याय च नमः। शक्व्याय च फेन्याय च नमः। श्रीगत्याय च प्रवाहनाय च नमः। किगुंशिलाय च क्षयणाय च नमः। कपर्दिने च पुलस्ताये च नमः। इरिण्याय च प्रपथ्याय च नमो गृज्याय च गोष्याय च नमस्तल्प्याय च गेह्याय च नमो हृदयाय च निवेद्याय च नमः। काट्याय च गह्वरेष्ठाय च नमः। सुख्याय च हर्याय च नमः। पागुंसव्याय च रजस्याय च नमो लोप्याय चोल्लप्याय च नमः। ऊर्व्याय च सूर्व्याय च नमः। पर्णाय च पर्णसदाय च नमः। उद्गुर्माणाय च विघ्नते च नमः। आकिदते च प्रथिदते च नमः। एकोकृद्भ्यो धनुकृद्भ्यः नमो नमो वः। गिरिकेभ्यो देवानागुं हृदयेभ्यो नमो विचिन्वर्गेभ्यो नमो विक्षिणकेभ्यो नमः। आनिर्हतेभ्यः द्रापे अन्धसस्पते दरिद्रनीललोहिता आसां प्रजानामेकां पशूनां मा भेर्मारोङ्गोचनः किञ्चन ममत इमा रुद्राय तवसे कपर्दिने क्षयद्वीरा यप्रभरा महेमतीः जथा शमसद्विपदे चतुष्पदे विश्वं पुष्टं ग्रामे अस्मिन्ननातुरं मा जाते रुद्रशिवा तनुः शिवा विश्वाहा भेखजी शिवा ऋतस्य भेखजी तया नो मृडजीवसे परिणो रुद्रस्य हेतिर्वृणक्तु परिते कस्य दुर्मतिरगायोः अवस्थिरा मघवद्भ्यस्तानुक्वमीर्ध्वस्तो कायतनयाय मृड मीडुष्टमशिवतमशिवो नः सुमना भव परमे वृक्ष आयुधन्निधाय कृत्तिं वसान आचर पिनाकं बिभ्रनागहि विकिरिद्रविलोहित नमस्ते अस्तु भगवः जास्ते सहस्रगुं हेतयोन्यमस्मन्निव पन्तु ताः सहस्राणि सहस्रशो बाहोस्तव हेतयः तासामीशानो भगवः पराचीना मुखाकृति असंख्याता सहस्राणि जे। रुद्रा अधिभूम्यां एका गुंसहस्रयो जने वधन्वानि तन्वासि अस्मिन् महत्यर्णवेऽन्तरिक्षे भवा अधि एका गुंसहस्रयो जने वधन्वानि तन्वासि नीलग्रीवाः शितिकण्ठादिवगुं रुद्रा उपश्रिताः एका गुंसहस्रयो जने वधन्वानि तन्वासि नीलग्रीवाः शितिकण्ठाः सर्वा अधः क्षमाचराः एका गुंसहस्रयो जने वधन्वानि तन्वासि जे वृक्षे कुशकपिञ्जरा नीलग्रीवा विलोहिताः एका गुंसहस्रयो जने वधन्वानि तन्वासि जे भूतानामधिपतयो विशिखासः कपर्दिनः एका गुंसहस्रयो जने वधन्वानि तन्वासि जे पथां पथिरक्षय ऐलवृदा आयुर्युधाः एका गुंसहस्रयो जने वधन्वानि तन्वासि जे तीर्थानि प्रचरन्ति श्रीका हस्तानि कङ्किणाः एका गुंसहस्रयो जने वधन्वानि तन्वासि जेने भुवि विद्यन्ति पात्रे कुपिबतो जनान्न एका गुंसहस्रयो जने वधन्वानि तन्वासि य एतावन्तश्च भूया गुंसश्च दिशो रुद्रा वितस्थिरे एका गुंसहस्रयो जने वधन्वानि तन्वासि नमोऽस्तु रुद्रेभ्यो जे दिवि येखां वर्खानि खावाः तेभ्यो दश प्राचीर्दश दक्षिणा दश प्रतीचीर्दशोदीचीर्दशोर्ध्वाः तेभ्यो नमो अस्तु तेनो मन्तु तेनो मृडयन्तु ते जन्तिमो जश्चनो द्वेष्टितमे काञ्चं मे दद्मः नमोऽस्तु रुद्रेभ्यो जेन्तरिक्षे जेखां वात इखवः तेभ्यो दश प्राचीर्दश दक्षिणा दश प्रतीचीर्दशोदीचीर्दशोर्ध्वाः तेभ्यो नमो अस्तु तेनो वन्तु तेनो मृडयन्तु ते जन्तिमो जश्चनो द्वेष्टितमे काञ्चं मे दद्मः नमोऽस्तु रुद्रेभ्यो जे पृथिव्यां जे कामन्नमिभवः तेभ्यो दश प्राचीर्दश दक्षिणा दश प्रतीचीर्दशोदीचीर्दशोर्ध्वाः तेभ्यो नमो अस्तु तेनो वन्तु तेनो मृडयन्तु ते जन्तिमो जश्चनो द्वेष्टितमे काञ्चं मे दद्मः। हरिः ॐ मा वयगुं सोमव्रते तव मनस्तनु गुबिभ्रतः प्रजावन्तः सचेमहि एकते रुद्रभागः सहस्वस्राम्बिकया अञ्जुकस्वस्वाहैकते रुद्रभाग आकुस्ते पशुः अवरुद्रमदि महजमदेवन्त्र्यम्बकं यथा नो वस्य संस्कारद्यथा नः श्रेयसंस्कारद्यथा नो व्यवसाय यात। भेखजमसि भेखजङ्गवे स्वाय पुरुषाय भेखजम्म सुखं मेघाय मेख्यै त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनं मा उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् त्र्यम्बकं यजामहे सुगन्धिं पतिवेदनं मा उर्वारुकमिव बन्धनादितो मुक्षीयमामुतः एतत्ते रुद्रा वसन्तेन परो मूजवतोतीः अवततधन्वा पिनाकावसः कृत्तिवासा अहिगुंसन्नः शिवोतीः ध्यायुखं जमदग्नेः कश्यपस्य त्र्यायुखं मा यद्देवे पुत्र्यायुखं तन्नो अस्तु त्र्यायुखं मा शिवो नामासि स्वरितिस्ते पिता नमस्ते अस्तु मामाहि गुंसीः निवर्तयाम्यायुखेन्नाद्याय प्रजननाय राजशोकाय सुप्रजास्वाय सुवीर्याय हरिः ॐ उग्रश्च भीमश्च ध्वान्तश्च धूरिश्च सासमाश्च वियुवाच विक्षिपः स्वाहा अग्निगुं हृदये नाशनिगुं हृदयाग्रेण पशुपतिं कृष्णहृदयेन भवं जघ्न सर्वं मदस्नाभ्यामीशानं मन्युना महादेवमन्तः वर्षव्येनो ग्रन्देवं वनिष्ठुना वसिष्ठानुः सिंगिनिकोशाभ्यां पुरल्लोहितेन मित्रगुं सौव्रतेन रुद्रं दौर्व्रतेनेन्द्रं प्रक्रीडेन मरुतो बलेन साध्यान् प्रमुदा भवस्य कण्ठगुं रुद्रस्यान्तः पार्श्व्यं महादेवस्य जगच्छर्वस्य वनिष्ठुः पशुपतेः पुरीतत लोमभ्यः स्वाहा लोमभ्यः स्वाहा त्वचे स्वाहा त्वचे स्वाहा लोहिताय स्वाहा लोहिताय स्वाहा मेदोभ्यः स्वाहा मेदोभ्यः स्वाहा मागुंसेभ्यः स्वाहा मागुंसेभ्यः स्वाहा स्नामभ्यः स्वाहा स्नामभ्यः स्वाहा स्तभ्यः स्वाहा स्तभ्यः स्वाहा मज्जभ्यः स्वाहा मज्जभ्यः स्वाहा रेतसे स्वाहा पायवे स्वाहा आयासाय स्वाहा प्रायासाय स्वाहा संन्यासाय स्वाहा वियासाय स्वाहोद्यासाय स्वाहा शुचे स्वाहा शोचते स्वाहा शोचमानाय स्वाहा शोकाय स्वाहा तपसे स्वाहा तप्यते स्वाहा तप्यमानाय स्वाहा तप्ताय स्वाहा धर्माय स्वाहा निकृत्यै स्वाहा प्रायश्चित्यै स्वाहा एकजाय स्वाहा यमाय स्वाहान्तकाय स्वाहा मृत्यवे स्वाहा ब्रह्मणे स्वाहा ब्रह्महत्यायै स्वाहा विश्वेभ्यो देवेभ्यः स्वाहा द्यावा पृथिवीभ्यागुं स्वाहा हरिः ॐ वाचश्च मे प्रसवश्च मे प्रयतिश्च मे प्रसितिश्च मे धीतिश्च मे क्रतुश्च मे स्वरश्च मे श्लोकश्च मे स्रवश्च मे श्रुतिश्च मे ज्योतिश्च मे स्वश्च मे यज्ञेन कल्पन्तां मा प्राणश्च मे पानश्च मे व्यानश्च मे शुश्च मे चित्तं च म आधीतं च मे। वाक् च मे मनश्च मे चक्षुश्च मे श्रोत्रं च मे दक्षश्च मे बलं च मे दिव्येन कल्पन्तां मा ओजश्च मे सहश्च म आत्मा च मे तनुश्च मे शर्म च मे वर्म च मे गानि च मे श्रीणि च मे परोगुङ्कि च मे शरीराणि च म आयुश्च मे धरा च मे जज्ञेन कल्पन्तां मा ज्येष्ठं च म आधिपत्यं च मे मन्युश्च मे वामश्च मे मश्च मे मश्च मे जेमा च मे महिमा च मे वरिमा च मे प्रतिमा च मे वचिमा च मे त्राघिमा च मे वृद्धं च मे वृद्धिश्च मे जिज्ञेन कल्पन्तां मा सत्यं च मे श्रद्धा च मे जगच्च मे धनं च मे विश्वं च मे महश्च मे क्रीडा च मे मोदश्च मे जातं च मे जनिक्यमाणं च मे सूक्तं च मे सुकृतं च मे जज्ञेन कल्पन्तां मा ऋतं च मे मृतं च मे यक्ष्मं च मे नामय च मे जीवातुश्च मे दीर्घायुत्वं च मे नमित्रं च मे भयं च मे सुखं च मे शयनं च मे सुखाश्च मे सुदिनं च मे जज्ञेन कल्पन्तां मा गन्ता च मे धर्ता च मे क्षेमश्च मे धृतिश्च मे विश्वं च मे महश्च मे संविच्च मे गात्रं च मे सुश्च मे रसुश्च मे शीलं च मे लयश्च मे जज्ञेन कल्पन्तां मा सञ्च मे मयश्च मे प्रियं च मे नुकामश्च मे कामश्च मे सौमनसश्च मे भगश्च मे द्रविणं च मे भद्रं च मे श्रेयश्च मे वसीयश्च मे यशश्च मे यज्ञेन कल्पन्तां मा ऊर्ध्व च मे सूनृता च मे अयश्च मे रसश्च मे घृतं च मे मधु च मे सतिश्च मे सपीतिश्च मे त्रिकिश्च मे वृष्टिश्च मे जैत्रं च म औद्वीर्यं च मे यज्ञेन कल्पन्तां मा रयिश्च मे रायश्च मे पुष्टं च मे पुष्टिश्च मे विभु च मे प्रभु च मे पूर्णं च मे पूर्णतरं च मे कुयवं च मे क्षितं च मे नं च मे चुश्च मे यज्ञेन कल्पन्तां मा वित्तं च मे वेद्यं च मे भूतं च मे भविष्य च मे सुगं च मे सुपथ्यं च मरिद्धं च मरिद्धिश्च मे तृप्तं च मे तृप्तिश्च मे मतिश्च मे सुमतिश्च मे यज्ञेन कल्पन्तां मा व्रीहयश्च मे जवाश्च मे माघाश्च मे नीलाश्च मे मृगाश्च मे हवाश्च मे प्रियङ्गवश्च मे नवश्च मे श्यामाकाश्च मे नीवाराश्च मे गोधूमाश्च मे मसूराश्च मे यज्ञेन कल्पन्तां मा अस्मा च मे मृत्तिका च मे गिरयश्च मे पर्वताश्च मे शिखराश्च मे वनस्पतयश्च मे हिरण्यं च मे यश्च मे श्यामं च मे लोहं च मे शीसं च मे प्रभु च मे यज्ञेन कल्पन्तां मा अग्निश्च म आपश्च मे वीरुधश्च म ओषधयश्च मे कृष्णपच्याश्च मे ग्राम्याश्च मे पशव आरण्याश्च मे वित्तं च मे वित्तिश्च मे भूतं च मे भूतिश्च मे यज्ञेन कल्पन्तां मा वसु च मे वसतिश्च मे कर्म च मे शक्तिश्च मे अर्थश्च म एमश्च म क्रिया च मे गतिश्च मे यज्ञेन कल्पन्तां मा अग्निश्च म इन्द्रश्च मे सोमश्च म इन्द्रश्च मे सविता च म इन्द्रश्च मे सरस्वती। बृहती च म इन्द्रश्च मे ऊका च म इन्द्रश्च मे बृहस्पति च म इन्द्रश्च मे जज्ञेन कल्पन्तां मित्रश्च म इन्द्रश्च मे वरुणश्च म इन्द्रश्च मे धाता च म इन्द्रश्च मे त्वष्टा च म इन्द्रश्च मे मरुतश्च म इन्द्रश्च मे विश्वे च मे देवा इन्द्रश्च मे जज्ञेन कल्पन्तां पृथिवी च म इन्द्रश्च मेऽन्तरिक्षं च म इन्द्रश्च मे द्यौश्च म इन्द्रश्च मे समाश्च म इन्द्रश्च मे नक्षत्राणि च म इन्द्रश्च मे दिशश्च म इन्द्रश्च मे जज्ञेन कल्पन्तां अगुंसुश्च मे रश्मिश्च मे धाभ्यश्च मे दिवश्च म उपागुंसुश्च मे अन्तर्जामश्च म ऐन्द्रवायवश्च मे मैत्रावरुणश्च म आश्विनश्च मे प्रतिप्रस्थानश्च मे शुक्रश्च मे मन्त्री च मे जज्ञेन कल्पन्तां आग्रयणश्च मे वैश्वदेवश्च मे ध्रुवश्च मे वैश्वानरश्च म ऐन्द्राग्नश्च मे महावैश्वदेवश्च मे मरुत्वतीयाश्च मे निकेवल्यश्च मे सावित्रश्च मे सारस्वतश्च मे पात्नीवतश्च मे हारियोजनश्च मे जज्ञेन कल्पन्तां श्रुतश्च मे चमसाश्च मे वायव्यानि च मे रोडकलशश्च मे ग्रावाणश्च मे त्रिभवणे च मे भूतभृच्च म आधवनीयश्च मे वेदिश्च मे वरहिश्च मे वभृतश्च मे स्वगाकारश्च मे जज्ञेन कल्पन्तां मे धर्मश्च मेऽर्कश्च मे सूर्यश्च मे प्राणश्च मे स्वमेधश्च मे पृथिवी च मे दितिश्च मे दितिश्च मे द्यौश्च मेऽङ्गुलयः चत्वारयो दिशश्च मे जज्ञेन कल्पन्तां वृतं च मरितवश्च मे तपश्च मे संवत्सरश्च मे होरात्रे ऊर्वष्ठीवे बृहद्रथन्तरे च मे जज्ञेन कल्पन्तां एका च मे त्रिस्रश्च मे त्रिस्रश्च मे पञ्च च मे पञ्च च मे सप्त च मे सप्त च मे नव च मे नव च म एकादश च म एकादश च मे त्रयोदश च मे त्रयोदश च मे पञ्चदश च मे पञ्चदश च मे सप्तदश च मे सप्तदश च मे नवदश च मे नवदश च म एकविंशतिश्च म एकविंशतिश्च मे त्रयोविंशतिश्च मे त्रयोविंशतिश्च मे पञ्चविंशतिश्च मे पञ्चविंशतिश्च मे सप्तविंशतिश्च मे सप्तविंशतिश्च मे नवविंशतिश्च मे नवविंशतिश्च म एकत्रिंशच्च म एकत्रिंशच्च मे त्रयस्त्रिंशच्च मे जज्ञेन कल्पन्तां चतस्रश्च मे षष्टौ च मे षष्टौ च मे द्वादश च मे द्वादश च मे षोडश च मे षोडश च मे द्विविंशतिश्च मे द्विविंशतिश्च मे चतुर्विंशतिश्च मे चतुर्विंशतिश्च मे षट्विंशतिश्च मे षट्विंशतिश्च मे द्वात्रिंशच्च मे द्वात्रिंशच्च मे षट्त्रिंशच्च मे षट्त्रिंशच्च मे चत्वारिंशच्च मे चत्वारिंशच्च मे चतुश्चत्वारिंशच्च मे चतुश्चत्वारिंशच्च मे षट्चत्वारिंशच्च मे जज्ञेन कल्पन्तां त्रयश्च मे त्रयी च मे द्वितीयवाट् च मे द्वितीयौ हि च मे पञ्चाविश्च मे पञ्चावी च मे त्रिवत्सश्च मे त्रिवत्सा च मे तुर्जवाट् च मे तुर्जौ हि च मे जज्ञेन कल्पन्तां पष्टवाट् च मे पष्टौ हि च म उक्षा च मे वशा च मरिकवश्च मे हेयश्च मे नड्वाश्च मे हेयश्च मे जज्ञेन कल्पन्तां वाजाय स्वाहा प्रसवाय स्वाहा। तेजाय स्वाहा क्रतवे स्वाहा वशवे स्वाहा कर्पतये स्वाहा मुग्धाय स्वाहा मुग्धाय वैनगुंसिनाय स्वाहा विनगुंसिन आन्त्यायनाय स्वाहान्त्याय भुवनाय स्वाहा भुवनस्य पतये स्वाहा धिपतये स्वाहा प्रजापतये स्वाहा इयन्ते राणित्राय जन्तासि जमन ऊर्जे त्वा पृष्ठे त्वा प्रजानां त्वाधिपत्याय आयुर्जज्ञेन कल्पतां प्राणो जज्ञेन कल्पतां चक्षुर्जज्ञेन कल्पतां श्रोत्रं जज्ञेन कल्पतां वाग्जज्ञेन कल्पतां मनो जज्ञेन कल्पताम् आत्मा जज्ञेन कल्पतां ब्रह्मा जज्ञेन कल्पतां ज्योतिर्जज्ञेन कल्पतां मुसजज्ञेन कल्पतां पृष्ठं जज्ञेन कल्पतां जज्ञो जज्ञेन कल्पतां सोमश जजुश्च ऋक्च साम च बृहच्च रथन्तरं च स्वदेवा अगन्मामृता अभूम प्रजापतेः प्रजा अभूम वेट् स्वाहा। हरिः ॐ ऋचं वाचं प्रपद्ये मनोजयुः प्रपद्ये साम प्राणं प्रपद्ये चक्षुः श्रोत्रं प्रपद्ये वागोजः सहौजो मयि प्राणापानौ जन्मे छिद्रं चक्षुषो हृदयस्य मनसो वादितृणं बृहस्पतिर्मे तत्तदातु षण्णो भवतु भुवनस्य यस्पतिः भूर्भुवः स्वः। गायत्री मन्त्रः कया नश्चित्र आभुवदूति सदा विधः सखा गया सचिष्टया वृता कस्त्वा सत्यो मदानामगुं हिष्टो मत्सगन्धसः गृह्णातिदारुजे वसु अविगुणः सखीनामभिता जरित्रीणां सतं भवास्यूतिभिः कया त्वन्न ऊत्या विप्रमन्दसे बृहन्न कया स्तोत्रिभ्य आभर इन्द्रो विश्वस्य राजति शन्नो अस्तु द्विपदे सञ्चतुष्पदे शन्नो मित्रः शं वरुणः शन्नो भवत्वर्यमा शन्न इन्द्रो बृहस्पतिः शन्नो विष्णुरुक्रमः शन्नो वातः पवतागुंसन्नस्तपतु सूर्यः शन्नः कनिक्रदद्देवः पर्जन्यो अभिवर्धतु आहानितं भवन्तु नः सगुं रात्रिः प्रतिधीयताम् शन्न इन्द्राग्नि भवतामवोभिः शन्न इन्द्रा वरुणा रातहव्या शन्न इन्द्रा भूगणा वाजसातौ समिन्द्रा सोमा सुविताय संजो शन्नो देवी रविष्टाय आपो भवन्तु पीतये संजो रविस्रवन्तु नः स्योना पृथिविनो भवान् वृक्षर निवेशनि गच्छानः सर्वसप्रथाः आपो हिष्ठामयो भुवस्तान ऊर्जे दधातन महेरणाय चक्षसे यो वः शिवतमो रसस्तस्य भाजयते हनः उषतीरिव मातरः तस्मा अरङ्गमाभवो यक्षयाय जिन्वथ आपो जनयथा जनः यौशान्तिरन्तरिक्षगुं शान्तिः पृथिवी शान्तिरापः शान्तिरोखदयः शान्तिः वनस्पतयः शान्तिर्विश्वे देवाः शान्तिर्ब्रह्म शान्तिः सर्वगुं शान्तिः शान्तिरेव शान्तिः सामा शान्तिरेधि। यते द्रिगुं भामा मित्रस्य मा चक्षुभा सर्वाणि भूतानि समीक्षन्तां मा मित्रस्य हञ्चक्षुभा सर्वाणि भूतानि समीक्षे मित्रस्य चक्षुभा समीक्षामहे। द्विते द्रिगुं हमा योक्ते सन्दृशिजीव्या संयोक्ते सन्दृशिजीव्या सम्मा नमस्ते हरसे शोचिके नमस्ते अस्वचिके अन्यास्ते अस्मत्तपन्तु हेतयः आवको अस्मभ्यगुं शिवो भव। नमस्ते अस्तु विद्युते नमस्ते स्तनयित्नवे नमस्ते भगवन्नस्तु यतः स्वः समीहसे यतो यतः समीहसे ततो नो अभयं कुरु। सन्नः गुरुप्रजाभ्यो भयन्नः पशुभ्यः सुमित्रियान् आप ओगधयः सन्तु दुर्मित्रियास्तस्मै सन्तु योऽस्मान् द्वेषियं च वयं द्विमः। चक्षुरेव हितं पुरस्ताच्छुक्रमुच्चरत वशेम शरदः शतं जीवेम शरदः शतगुं शृणुयाम शरदः शतं प्रब्रवाम शरदः शतमदीनाः स्याम शरदः शतं भूयश्च शरदः शतात्। हरिः ॐ। स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु। पयः पृथिव्यां पय ओखरीगुपयो दिव्यन्तरिक्षे पयोधाः पयवतीः प्रदिशः सन्तु भयं मा विष्णोरराटमसि विष्णोः शक्तेस्तो विष्णोः शिवगति विष्णोर्ध्रुवोऽसि वैष्णवमसि विष्णवे त्वा अग्निर्देवता वातो देवता सूर्यो देवता चन्द्रमा देवता वसवो देवता रुद्रा देवता गिर्या देवता मरुतो देवता विश्वे देवा देवता बृहस्पतिर्देवतेन्द्रो देवता वरुणो देवता। ॐ सद्यो जातं प्रपद्यामि सद्यो जाताय वै नमो नमः। भवे भवे नातिभवे भवस्य मां भवोद्भवाय नमः। वामदेवाय नमो ज्येष्ठाय नमः श्रेष्ठाय नमो रुद्राय नमः कालाय नमः कलविकरणाय नमो बलविकरणाय नमो बलाय नमो बलप्रमदनाय नमः सर्वभूतदमनाय नमो मनोन्मनाय नमः। अघोरेभ्यो दघोरेभ्यो घोरघोरतरेभ्यः सर्वेभ्यः सर्वसर्वेभ्यो नमस्ते अस्तु रुद्ररूपेभ्यः। तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात्। ईशाना सर्वविद्यानां ईश्वरः सर्वभूतानां ब्रह्माधिपतिर्ब्रह्मणोऽधिपतिर्ब्रह्मा शिवो मे अस्तु सदा शिवो मा शिवो नामाशिस्वरिस्ते पिता नमस्ते अस्तु मा ऋग्गुंसीः निवर्तयाम्यायुधे नाद्याय प्रजननाय राय स्वोखाय सुप्रजास्वाय सुवीर्याय विश्वानि देव सवितर्दुरितानि पराशुव जगद्रं तन्न आशुव यौः शान्तिरन्तरिक्षगुं शान्तिः पृथिवी शान्तिरापः शान्तिरोषधयः शान्तिः वनस्पतयः शान्तिर्विश्वे देवाः शान्तिर्ब्रह्म शान्तिः सर्वगुं शान्तिः शान्तिरेव शान्तिः सामा शान्तिरेधि। ॐ सर्वेषां वा एकवेदानागुरसो। वचसा मा सर्वे कामे वै न मे तद्वेदाना गुङ्ग्रसेना विकिञ्चति। ॐ शान्तिः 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 सुशान्तिर्भवतु सर्वारिष्टशान्तिर्भवतु। अनेन कृतेन श्रीरुद्राभिषेककर्मणा श्रीभवानी शङ्कर महारुद्रः प्रीयतां नमः।